ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां निमन्त्रणस्थले अनुमानं कथं भवति इति दृष्टम्। वैदिकस्थले कथम् अनुमानमित्यादि दृश्यते। वैदिकलिङ्गस्थले अनुमितिप्रकारनिरूपणम्। वेदेपि लिङ्गादिश्रवणोत्तरकालं व्यापारत्वरूपेण व्यापाररूपपदार्थोपस्थित्या निरुक्तसम्बन्धेन व्यापारवती यागादिकृतिरिति शाब्दबोधे जाते सम्बन्धस्य तत्त्वेन जिज्ञासायां वेदस्थलिङ्गादिप्रेरितोऽहं पाकादिकरोमीति व्यवहारात् इत्यादिव्यवहारात् यागविषयकृतिसम्बन्धाच्च तस्य लिङ्गादिनिष्ठत्वं यागेयं प्रवर्तताम् इत्याकारकत्वञ्च अवगम्यते। वैदिकं वाक्यं स्वीकृत्य पुनः तत्र कथं भवति इति निरूपितं। यतोहि पूर्वं तावत् लौकिकवाक्यानुरोधेन विचारः कृतः। तत्र देवदत्तस्य चेदिति लौकिकवाक्यानुरोधेन निमन्त्रणस्थले राजाज्ञा इत्यादिषु स्थलेषु विचारः कृतः। इदानीं वैदिकस्थले विशेषतः अत्राप्येवमेव भविष्यति इत्येवं वक्तुम् आरब्धम्। लिङ्गादिश्रवणोत्तरकालं यजेत स्वर्गकामः इत्यादि लिङ् वर्तते। तादृशलिङ्गादिश्रवणोत्तरकालं व्यापारत्वरूपेण व्यापाररूपपदार्थोपस्थित्या इत्येवमस्ति। नाम व्यापारत्वरूपेण नाम सामान्यरूपेणैव व्यापारः उपस्थितो भवति इत्येवम्। तत्र व्यापारविशेषः न अवधारितः एतावता इत्यर्थः। अतः व्यापारत्वरूपेण व्यापाररूपपदार्थोपस्थित्या सामान्यतः एव व्यापारः अवधारितः अस्ति। निरुक्तसम्बन्धेन व्यापारवती यागादिकृतिरिति शाब्दबोधे जाते। निरुक्तसम्बन्धेन नाम तादृशव्यापारप्रयुक्ता कृतिः इति बोधः तावदेव प्रयुक्तत्वम् इत्यादि। प्रथमतः केवलं प्रयुक्तत्वम् इत्यवगम्यते तावदेव। यागादिकृतिरिति शाब्दबोधे जाते सम्बन्धस्य तत्त्वेन जिज्ञासायाम् अस्तु इदानीं प्रयुक्तत्वमपि कीदृशं प्रयुक्तत्वम् इति तत्त्वेन जिज्ञासायां वेदस्थलिङ्गादिप्रेरितोऽहं यागादि करोमि इति व्यवहारात्। यथा लोके चैत्रप्रेरितोऽहं पचामि इति व्यवहारः तद्वदत्र कश्चित् एतद्वाक्यं श्रुत्वा यागाद्यनुष्ठानं करोति चेत् वाक्यं नाम यजेत स्वर्गकामः इति वाक्यं श्रुत्वा यागाद्यनुष्ठानं करोति तस्य निकटे गत्वा पृच्छते किमर्थं भवता यागः क्रियते? स्वर्गसिद्ध्यर्थं यागः क्रियते। अस्तु स्वर्गसिद्धिः इति तादृशस्वर्गसिद्ध्यर्थं यागः कर्तव्यः इति भवता कथं ज्ञातम् इति चेत् लिङ्गादिप्रेरित अहं करोमि इत्येवं सः वदति। वेदस्थलिङ्गादिप्रेरितो अहं यागादि करोमि। नाम वेदे उक्तमस्ति इति कृत्वा अहं करोमि इति वाक्यं वदति। तत्रापि वेदे बहु किञ्चित् उक्तं वाजवींशे एतत् वायुर्वैक्षेपिष्ठा देवता तद्वाक्यं तेन नोदाह्रियते अपितु यजेत स्वर्गकामः इति वेदे उक्तमस्ति इति। अतः तत्र लिङ् एव अभिप्रेतमस्ति इत्येवम्। आदिशब्देन लोट् इत्यादीनां ग्रहणमत्र कर्तुं शक्यते। अतः वेदस्थ तादृशलिङ्गादिकम् अस्ति लिङ् वाक्यमस्ति विधिवाक्यमस्ति इति कृत्वा तेन प्रेरितः अहं यागादि करोमि इति यस्मात् सः वदति तादृशव्यवहारात् यागविषयकृतिसम्बन्धाच्च तादृशव्यवहारः अस्ति। अनेन व्यवहारेण किं ज्ञायते इति चेत् अयं व्यापारः लिङ्निष्ठः इति ज्ञायते। यथा चैत्रप्रेरितोऽहं यागादि एतत् पाकं करोमि इति यदि उच्यते तर्हि सः व्यापारः चैत्रनिष्ठः यथा अवगम्यते तत्र वेदस्थलिङ्गादिप्रेरितोऽहं यागादि करोमि इति व्यवहारः अस्ति इति कृत्वा सः व्यापारः लिङ्गादिनिष्ठः इति ज्ञातुं शक्यते। सम्यगस्ति। तादृशव्यवहारात् अयम् एकः अंशः। यागविषयकृतिसम्बन्धाच्च अयमपरः अंशः। इदानीम् आकारः व्यापारस्य आकारलाभः कथं भवति
इच्छारूपत्व अवगमः कथं भवति? इच्छारूपत्वमिति न क्षन्तव्यः, इच्छारूपत्वं लोके अत्र व्यापारविशेषः इति कथम् अवगम्यते इति तदर्थमुक्तं यागविषयकृतिसम्बन्धाच्च। यागकर्णिकायां कृतौ अयं व्यापारः प्रयोज्यत्वसम्बन्धेन अन्वितः अस्ति इति कृत्वा यागविषयकृतिसम्बन्धः स्य व्यापारस्य वर्तते इति इत्येतदनुरोधेन च किम् अवगम्यते? यागेयं प्रवर्ततामित्याकारकत्वम् अवगम्यते। अतः तस्य लिङ्गादिनिष्ठत्वं यागेयं प्रवर्ततामित्याकारकत्वञ्च अवगम्यते। प्रथमस्य प्रथमेन सह सम्बन्धः। वेदस्थलिङ्गादिप्रेरितो हि यागादि करोमि इति व्यवहारेण लिङ्गादिनिष्ठत्वम् अवगम्यते। यागविषयकृतिसम्बन्धात् यागेयं प्रवर्तताम् इत्याकारकत्वञ्च अवगम्यते इत्येवं तत्र अन्वयः अस्ति इति अंशद्वयं लब्धम्। लिङ्गादिनिष्ठ यागेयं प्रवर्ततामित्याकारकः व्यापारः, कश्चन व्यापारविशेषः इत्येवम्। अत एव वर्णात्मकलिङ्गादेर्नित्यत्वात् तद्वृत्त्यलौकिकधर्मस्यापि नित्यत्वम्। अयं यः व्यापारः सः कीदृशः इति जिज्ञासायामुच्यते। सः नित्यपदार्थः अस्ति वर्णात्मकलिङ्गादेर्नित्यत्वात्। अयं लिङ्गादिनिष्ठः अस्ति इति इदानीं निरूपितमस्ति। तादृश लिङ्गादि निष्ठत्व यद्वर्तते तत् व्यवहारानुरोधेन अस्माभिः स्वीकृतमस्ति। वेदस्थलिङ्गादिप्रेरितोऽहम् इत्यादि व्यवहारानुरोधेन अस्माभिः लिङ्गादिनिष्ठत्वं स्वीकृतं। पूर्वम् अयं विचारोऽपि कृतः इच्छानिष्ठत्वं वा लिङ्गादिनिष्ठत्वं वा इति चेत् लिङ्गादिनिष्ठत्वमेव स्वीक्रियते, इच्छया सह विनिगमनविरहः नास्ति इति व्याख्याने मूले अयं विषयः नागतः आसीत्। व्याख्याने अयं विषयः अस्माभिः दृष्टः। इच्छा तात्कालिकी अस्ति, लिङ् शब्दस्तु नित्यः अस्ति, अतः विनिगमनाविरहो नास्ति इत्येवम्। इदानीमपि तथा लिङ्गादिनिष्ठत्वाङ्गीकारे नित्यत्वसिद्धिरपि भवति इति ग्रन्थकारः वदति। तेन इच्छायां तद् ग्रहणं नापेक्षते इत्यपि अंशः अत्र द्योत्यते। अत एव यस्मात् लिङ्गादिनिष्ठत्वं स्वीकृतं तस्मादेव तस्य नित्यत्वं साधयितुं शक्यते। किमर्थं? वर्णात्मकलिङ्गादेर्नित्यत्वात्। आश्रीभूतः लिङ् यः वर्तते सः नित्यः अस्ति इति कृत्वा तद्वृत्त्यलौकिकधर्मस्यापि नित्यत्वम् अङ्गीकर्तुं शक्यते। अयं हेतुहेतुमद्भावः तथा न वर्तते, यतोहि आकाशस्य नित्यत्वेपि तद्वृत्तिशब्दस्य नित्यत्वं नाङ्गीक्रियते नैयायिकैरुच्यते। आत्मनः नित्यत्वेपि तद्वृत्तिज्ञानस्य नित्यत्वं नाङ्गीक्रियते। नाम पृथिवीपरमाणुः नित्यश्चेदपि तद्वृत्तिरूपरसगन्धस्पर्शाः नित्याः इति न स्वीक्रियन्ते। पाकेन रूपादिनाशः तत्र भवति। अतः अत्र वर्णात्मकलिङ्गादेर्नित्यत्वम् अस्तीति कृत्वा अलौकिकधर्मस्य नित्यत्वं कथं साधयितुं शक्यते? आश्रयः नित्यः अस्ति इति कृत्वा आश्रितः नित्यः इति कथं साधयितुं शक्यते इति प्रश्नः स्यात्। परन्तु तत्र अभिप्रायः कः इति चेत् अयं यद्यपि आश्रयस्य नित्यत्वे आश्रितस्य नित्यत्वसाधने व्यभिचारः भवेत् पूर्वोक्तस्थले तथापि अत्रयम् अलौकिकः धर्मः अस्ति, लौकिकः धर्मो नास्ति। अतः अलौकिकधर्मस्य नित्यत्वाङ्गीकारे बाधकं किञ्चित् नास्ति इत्येवम्। इदानीं तत्र अपूर्वविशेषाणामपि आश्रये आत्मनि विद्यमानत्वम् अस्ति, तेपि अलौकिकपदार्थाः एव वर्तन्ते इत्यादि न शङ्क्यं। नाम आत्मनि विद्यमानो धर्माधर्मो विहितकर्मजन्यः धर्मः, निषिद्धकर्मजन्यः यः धर्मः सोऽपि आत्मनि वर्तते, सः अलौकिकः अस्ति, लौकिकप्रमाणगम्यो नास्ति। अलौकिको नाम किं? लौकिकप्रमाणगम्यो नास्ति, तस्यापि नित्यत्वं नाङ्गीक्रियते। स्वर्गाद्युत्पत्तौ धर्मः नश्यति, नरकाद्युत्पत्तौ सति अधर्मः नश्यति।
उत्पत्तौ सति न उत्पत्तौ सत्याम् अधर्मः नश्यति इत्येवम् अलौकिकधर्मस्यापि अनित्यत्वम् आश्रयस्य नित्यत्वमस्ति अलौकिकधर्मत्वमपि स्वीकृतम् अतः नित्य आश्रय आश्रितत्वम् एवञ्च अलौकिकधर्मत्वम् इत्येतदुभयमपि पुण्यपापयोर्वर्तते परन्तु तथापि अनित्यत्वं स्वीकृतम् अस्ति इति पुनः समस्या अतः तदपि अत्र अलौकिकधर्मस्यापि इत्यनेन तादृश अलौकिकत्वं न अस्माभिः इदानीम् अत्र उपपादनार्थं कल्पितः अयं पदार्थः अस्ति स च इदानीं यावत् कालम् उपपादनार्थं नाम तादृशप्रवर्तनात्वोपपादनार्थं कल्पितः धर्मः अस्ति प्रवर्तनायाः उपयोगः कः प्रवृत्तिः सा च प्रवृत्तिः एतद्वाक्यं श्रुत्वा प्रलयपर्यन्तमपि कस्यचित् भवितुमर्हति प्रलयपर्यन्तमपि एतद्वाक्यं श्रुत्वा कश्चित् प्रवर्तितुं प्रभवति तर्हि तत्र प्रवर्तन अस्ति इत्येव वक्तव्यम् आन्तं प्रलयपर्यन्तम् अतः इत्येतत् सर्वम् अनुसन्धाय उच्यते तस्यापि नित्यत्वम् इत्येवम् तर्हि वर्णात्मकलिङ्गादेर्नित्यत्वादित्यादि हेतुकथनं किमर्थम् एवमेव उच्यताम् एतत् श्रुत्वा एतद्वाक्यं श्रुत्वा प्रलयपर्यन्तमपि केषाञ्चित् तत्र प्रवृत्तिर्भवति अतः अयं नित्यः इत्यादि किमर्थं नोच्यते इति चेत् अयमपि अंशः अत्र द्योतितो भवतु मीमांसकानां वर्णानां नित्यत्वमस्ति इत्येवमपि अंशः द्योतितो भवतु इत्येकम् द्वितीयम् इच्छया सह विनिगमनविरहः यः वर्तते सः वारणीयश्चेत् वर्णात्मकलिङ्गादेर्नित्यत्वमेव तत्र आश्रित्य वारयितुं शक्यते तावत् दूरं गन्तव्यमिति निर्बन्धः नास्ति प्रलयपर्यन्तं गन्तव्यमिति निर्बन्धो नास्ति तत्र कल्पितः धर्मः नाम अलौकिकधर्मः विनिगमनाविरहेण कल्प्यते इत्युक्तम् कल्पितः धर्मः किन्निष्ठः इति स्वीक्रियते इति जिज्ञासायां विनिगमनाविरहो भवति अयम् इच्छानिष्ठो वा लिङ्गादिनिष्ठो वा इति जिज्ञासायाम् इच्छानिष्ठः इति स्वीक्रियते इति विनिगमनाविरहः यः वर्तते तत्र विनिगमकमुच्यते इच्छापेक्षया वर्णात्मकलिङ्गादेर्नित्यत्वमस्ति इच्छायास्तु क्षणिकत्वमस्ति इति कृत्वा विनिगमनविरहः वारयते वारणकाले किमुच्यते इच्छापेक्षया वर्णात्मकलिङ्गादेर्नित्यत्वादेव लिङ्गे भवतु इत्येवम् उच्यते तस्मात् अत्र तत्र विनिगमकं यदुक्तं तदादाय अत्र निरूपणं कृतमस्ति नाम अयम् अलौकिकधर्मस्य नित्यत्वसाधने हेतुर्न हेतुः उच्यते चेत् व्यभिचारः भवति परमाणु रूपरसादिष्वपि व्यभिचारः अलौकिकधर्मत्वमिति उच्यते चेदपि पुण्यपापादिकमादाय अलौकिकत्वं नाम किं लौकिक इन्द्रिय अग्राह्यत्वं तर्हि पुण्यपापमादाय पुनः व्यभिचारः स्यात् अतस्तद्वारणार्थं प्रलय कालपर्यन्तमपि अस्य प्रवर्तनात्वेन व्यवहारः अस्ति अतः नित्यत्वम् अङ्गीकर्तव्यं भवति इत्यादि किञ्चित् वक्तव्यं येन नित्यत्वं साधयितुं शक्यते वस्तुतः परन्तु अत्र ग्रन्थकारः एतादृशं हेतुं किमर्थं वदति इति चेत् विनिगमनविरहकाले इच्छया सह विनिगमनविरहकाले विनिगमकत्वेन नित्यत्वं स्वीकृतमासीत् तस्मात् तन्नित्यत्वमादाय अत्र उक्तमस्ति तावदेव अन्यत् किमपि न तत्र इच्छापि कस्य इति सामान्यतः यः लिङ्गुच्चारणं करोति तस्य इच्छा इति स्वीक्रियते लोके सम्यगस्ति लिङ्गोच्चारणं सामान्यतः तत्र पदाति इत्यादि विशेषतः विचारः मास्तु सामान्यतः यः लिङ्गोच्चारणं करोति तस्य इच्छा अस्माभिः स्वीक्रियते तर्हि प्रकृते इदानीं लिङ्गोच्चारणम् अध्यापकः करोति अथवा पिता करोति अहरः सन्ध्यामुपासीत इत्येवं लिङ्गोच्चारणं करोति तादृश इच्छा तस्य इच्छा इत्यादि भवतु अध्यापकस्य इच्छा इत्यादि भवतु इत्यादि श्रमः स्यात् नाम इच्छायाः अपि तत्र ग्रहणम् इत्यादि कश्चित् पक्षः उत्तिष्ठेत् तद्वारणार्थं तर्हि लिङ्गादिनिष्ठत्वमित्येकान्ततः साधयितुं न शक्यते विनिगमनाविरहः अस्ति अतः तत्काले उच्यते नित्यत्वादित्येवं स एव अत्र उद्धृतः अस्ति हेतुः सम्यगस्ति तस्मादस्यापि नित्यत्वं सिद्धान्ते शब्दानां नित्यत्वं वार्तिकादौ व्यवस्थापितमस्ति अतः अयमंशः क्लिप्तः एव अस्ति इति अस्तु न च भ्रमप्रमासाधारण्येन तज्ज्ञानस्यैव अनुमितिजनकत्वात्
लोकवदेव तत् सिद्धौ प्रमाणाभावः। इदानीं किमुच्यते, अलौकिकधर्मः कश्चित् भवता कल्पितः अस्ति। तत्र लिङ्गादिप्रेरितोऽहम् इत्यादि व्यवहारः अस्ति, यागविषये कृतिसम्बन्धः अस्ति इति कृत्वा लिङ्गादिनिष्ठत्वं स्वीकृतं, यागेयं प्रवर्ततामित्याकारकत्वं स्वीकृतम्, अनन्तरं तस्य नित्यत्वं च अङ्गीकृतम्। एतादृशगौरवाद्यपेक्षया किमिति स्वीकुर्वन्तु, तादृशलिङ्ग अनुरोधेन अलौकिकधर्मस्य ज्ञानं प्रवर्तनायाः ज्ञानं भवतु। सा च प्रवर्तना कश्चित् वैदिकस्थले अलौकिकधर्मः इत्युच्यते, उच्यताम् सम्यगस्ति। परन्तु तज्ज्ञानं किं भवतु, भ्रमात्मकं भवतु। पदार्थोपस्थितिः इति न, पदार्थोपस्थितिरिति न, पदार्थोपस्थितौ प्रवर्तना अवगम्यते, सा च प्रवर्तना अपूर्व तादृश अलौकिकधर्मरूपः इत्येव अङ्गीकृतं तत्सर्वं भवतु। तावतापि सः धर्मः वेदस्थलिङ्गादिप्रेरितोः इत्यादि वाक्यानुरोधेन लिङ्निष्ठः इत्येव कल्पनीयमिति निर्बन्धो नास्ति। यागेयं प्रवर्तताम् इत्येवं कल्पनीयमिति निर्बन्धो नास्ति। सम्यगस्ति। तत्र तदनुरोधेन तादृशपदार्थोपस्थित्याद्युत्तरकाले शाब्दबोधो भवति, तदुत्तरकाले युष्माभिर्यद्यदुच्यते यागेयं प्रवर्ततामित्याकारक अलौकिकधर्मः वर्तते, स च लिङ्गादिनिष्ठः इत्यादि यद् उक्तं, तादृशहेतुज्ञानं यदस्ति, हेतुज्ञानं भ्रमप्रमसाधारण्येन अनुमितिं प्रति कारणं। सम्यगस्ति। तज्ज्ञानस्यैव अनुमितिजनकत्वात् कीदृशज्ञानं, भ्रमप्रमासाधारण्येन हेतुज्ञानम् अनुमितिं प्रति कारणं। सम्यगस्ति। तर्हि लोकवदेव तत्सिद्धौ प्रमाणाभावः। लोके यथा अलौकिकः धर्मः न सिद्ध्यति, तद् वैदिकस्थलेपि अलौकिकधर्मस्य सिद्धिर्न भवति इत्येवम्। तत्र भ्रमप्रमासाधारण्येन तज्ज्ञानस्यैव अनुमितिजनकत्वात् तत्र चिन्त्यम्। अत्र वस्तुतः धूमो नास्ति, धूमः वस्तुतः तत्र न वर्तते। विजातीयरूपेण तत्र एतत् तुषारादिकमस्ति, नाम तत्र सामान्यतः शैत्यप्रदेशे प्रातः प्रातः नद्याः जलस्य उपरि ईशते धूमवत् दृश्यते। तत्र सामान्यतः तथा भानं भवति, तुषाराणां तथा भानं भवति, धूमः इति भाति। तर्हि तद् दृष्ट्वा कस्यचित् बालकस्य भ्रमः जातः, धूमः अयं धूमः अस्ति इति भ्रमः जातः। तादृशधूमभ्रमेण तस्य वह्न्यनुमितिर्भवति। सम्यगस्ति। वह्न्यनुमितिर्भवितुमर्हति। अतः अनुमितिं प्रति किं कारणम् इति चेत् धूमः कारणं वा इति चेत् धूमः न कारणं। धूमः कारणं लिङ्गं कारणम् इति यदि उच्यते, लिङ्गं तत्र नास्ति, धूमः नास्ति इति कृत्वा व्यभिचारः स्यात्। अतः किमुच्यते, ज्ञानं कारणमित्युच्यते। यद्यपि धूमो नास्ति, तथापि धूमज्ञानं तु वर्तते। अतः भ्रमप्रमासाधारण्येन ज्ञानस्य कारणत्वम् अनुमितिं प्रति कारणत्वम् इति स्वीक्रियते। एवम् अन्यत्रापि इदानीं चिन्तयितुं शक्यते, यत् पर्वतः वह्निव्याप्य रासभवान् इति एवं परामर्शः निरूप्यते केनचित्। कश्चिदेवं निरूपयति, पर्वतः वह्निव्याप्य रासभवान् इति निरूपयति। तत् श्रुत्वा अन्यस्य यस्य विशेषतः तथा व्याप्तिज्ञानं नास्ति, सः किं चिन्तयति इति चेत् पर्वतः वह्निमान् इति तस्य अनुमितिर्भवति। किं चिन्तयति इत्यपेक्षया वह्निमान् इत्यनुमितिर्भवति तस्य। परन्तु परामर्शः प्रमात्मको वा इति चेत् परामर्शः न प्रमात्मकः, परामर्शः भ्रमात्मकः अस्ति। यतोहि वह्निव्याप्य रासभवान् इत्यस्मिन् स्थले रासभे वह्निव्याप्तिर्नास्ति। यद्यपि रासभः पर्वते अस्ति चेत् भवतु, तथापि रासभे वह्निव्याप्तिर्नास्ति। किमर्थं, वह्न्यभावाधिकरणे ह्रदेपि रासभः भवितुमर्हति। ह्रदे स्नानार्थं रासभः गतः इति चिन्त्यताम्।
अतः अन्यत्रापि स्थले रासभः भवति। अतः रासभे वह्निव्याप्तिर्नास्ति चेदपि तथा प्रयोगः कृतः। यस्य विशेषतः तथा व्याप्त्यादिज्ञानं नास्ति सः किं चिन्तयति? पर्वतः वह्निमान् इति चिन्तयति। अनुमितिः प्रमा वा भवतु भ्रमः वा भवतु तत्र अस्माकं विचारो नास्ति। अनुमितिजनकं ज्ञानं कीदृशमिति चेत् भ्रमात्मकमस्ति। मया स्थलद्वयमुक्तम्। नद्यां विशेषतः तुषारादिकमेवं दृष्ट्वा शैत्यकाले प्रातः प्रातः नद्याः उपरि तत्र आविः इति किञ्चित् दृश्यते। तद्दृष्ट्वा कस्यचित् एवं भ्रमः भवति, अयं धूमः इति एवं भ्रमः भवति। तादृश भ्रमानुरोधेन वस्तुतः सः धूमो नास्ति, तथापि भ्रमः जातः अयं धूमः इति। तदनुरोधेन तत् स्थलं वह्निमत् इति सः चिन्तयति। वस्तुतः तत्र धूमो नास्ति चेदपि अनुमितिर्जात। अतः तत्र किम् उच्यते? धूमज्ञानं कारणमित्युच्यते। ज्ञानस्य कारणत्वम् अङ्गीकार्यं भ्रमप्रमसाधारण्येन। तत्र तु भ्रमात्मकधूमज्ञानमस्ति इति कृत्वा अनुमितिर्भवति इति वक्तव्यम्। एवञ्च पर्वतः वह्निव्याप्तिरासभवान् इत्यादिषु स्थलेष्वपि किं भवति? अनुमितिर्दृष्टा अस्ति। अतः कदाचित् वह्निव्याप्य धूमवान् पर्वतः इत्येवमस्ति चेदपि अनुमितिर्भवति। अतः भ्रमात्मकहेतुज्ञानेनाप्यनुमितिर्भवति, प्रमात्मकहेतुज्ञानेनाप्यनुमितिर्भवति। अतः भ्रमप्रमासाधारण्येन हेतुविषयकज्ञानत्वेन तत्र व्याप्त्यादि परामर्शादिज्ञानत्वेन अनुमितिं प्रति कारणत्वम् अङ्गीक्रियते। प्रमात्वेन अङ्गीकारः इति नास्ति। अत एव ज्ञानत्वेन भ्रमप्रमासाधारण्येन इत्यनेन ज्ञानत्वं कारणतावच्छेदकं न तु प्रमात्वम् इत्येवम् अंशः द्योतितः। याथार्थ्यम् इत्यादिकमपि नास्ति, अनुमितिजनकत्वं स्वीक्रियते। तर्हि भ्रमः अप्यनुमितिजनकः भवति। तर्हि प्रकृतस्थले अयं विचारः किमर्थं निरूपितः इति चेत् इदानीं तादृशलिङ् शब्दश्रवणादनन्तरं पदार्थोपस्थितिर्भवति, प्रवर्तनायाः उपस्थितिर्भवति। अलौकिकधर्मः उत्तरकाले अस्माभिः अवगम्यते। प्रवर्तनायाः उपस्थितिर्भवति नाम व्यापारस्य उपस्थितिर्भवति। तदुत्तरकाले शाब्दबोधात् अनन्तरं स च व्यापारः लिङ्गादिनिष्ठः अलौकिकधर्मरूपः अस्ति, यागेयं प्रवर्ततामित्याकारकः अस्ति, स च नित्यः इत्येवं किञ्चित् अवधार्यते। इदं सर्वं शाब्दबोधोत्तरकाले अवधार्यते इत्येवम् इदानीमेव निरूपितम्। इत्याकारकत्वञ्च अवगम्यते शाब्दबोधादनन्तरम् इत्येवं निरूपितम्। इदं यत् सर्वमस्ति किं? लिङ्गादिनिष्ठ यागेयं प्रवर्ततामित्याकारक लिङ्गादिनिष्ठ अलौकिकधर्मः इति यदा अवधारणम् अलौकिकधर्मः तद्विषयीभूत कृति यागविषयकृतिसम्बन्धादित्यपि उक्तं। तदनुरोधेन तद्विषयीभूत कृतिविषयीभूत याग कृतिविषयत्वम् इति यद् हेतुज्ञानमस्ति तादृशहेतुज्ञानं किं भवतु? भ्रमात्मकं भवतु। तादृशहेतुज्ञानं किं भवतु? भ्रमात्मकं भवतु। तादृशभ्रमज्ञानेनैव अनुमितिः भवता अनुमितिः संसाधनीया। विधिरस्ति चेत् प्रवृत्तिरपेक्षते अन्ततो गत्वा। विधेः प्रवृत्त्यनुकूलत्वं रक्षणीयं। सत्यं तावन्मात्रम् अपेक्षते। तर्हि एतादृशं हेतुज्ञानं भ्रमात्मकं भवति। एवं भ्रमात्मकत्वसाधनेन किं विवक्षति नचकारः इति चेत् तादृश अलौकिकः धर्मः पुनः कल्पनीयः न भवति किल। अलौकिकः धर्मः अस्ति इति भवतां भ्रमः। अलौकिकः धर्मः अतिरिक्तः कश्चन नास्ति। वेदे तथा कश्चित् पदार्थः लिङ्गः लिङ्पदस्य उपरि कश्चित् धर्मः कल्पनीयः इति निर्बन्धो नास्ति। परन्तु तथा भवतां भाति, अलौकिकधर्मः अस्ति इति भवतां भाति, अयमस्ति भ्रमः। तादृशभ्रमानुरोधेनैव किं भविष्यति? अनुमितिर्भविष्यति, अनुपपत्तिर्नास्ति। तर्हि भ्रमेण अनुमितिः यदि उच्यते अग्रे प्रवृत्तिरपि भवति, तत्र अनुपपत्तिर्नास्ति। इष्टसाधनत्वाद्यनुमित्य प्रवृत्तिरग्रे भवति। अतः व्यापारस्य प्रवर्तनात्वं रक्षितमेव भवति इत्येवम् अन्यथापि उपपद्यते। अलौकिकधर्मम् अस्वीकृत्यापि यदि व्यापारस्य
प्रवृत्त्यनुकूलत्वम् उपपादयितुं शक्यते चेत् अलौकिकधर्म अङ्गीकारः किमर्थः? अलौकिकधर्मस्य अपेक्षा एव नास्ति इदानीं। वृथा युष्माभिः तेषु तेषु लिङ्पदेषु अतिरिक्तः अलौकिकधर्मः स्वीक्रियते, तस्य नित्यत्वं स्वीक्रियते। अनन्तरं पञ्चैव सविषयकपदार्थाः वर्तन्ते: ज्ञानम्, इच्छा, कृतिः, द्वेषः, एवञ्च भावनाख्यसंस्कारः। परन्तु अत्र अस्यापि यागेयं प्रवर्ततामित्याकारकत्वम् अङ्गीकार्यं, लिङ्गादिनिष्ठत्वम् इत्यादि बहु किञ्चित् कल्पनीयं भवति। तदपेक्षया भ्रमः इत्येव भवतु। भ्रमस्य वस्तुसाधकत्वं नास्ति। अतः अयं पदार्थः न कल्पनीयः भवति। विधेः प्रवर्तकत्वमपि उपपादितं भवति, विधेः प्रवर्तकत्वमपि रक्षितं भवति, अलौकिकधर्मः अपि न कल्पयितो भवति। अतः अन्यथापि उपपद्यते। किमर्थं युष्माभिः तादृश अलौकिकधर्मः अस्ति इति वस्तुतन्त्रे कल्प्यते इत्येवं प्रश्नः सम्यगस्ति। लोकवदेव तत्सिद्धौ प्रमाणाभावः। यथा लोके अलौकिकधर्मः न सिद्ध्यति, तद्वत् वैदिकस्थलेपि अलौकिकधर्मस्य सिद्धिर्मास्तु इति शङ्का तत्र उच्यते। वेदोत्थज्ञानस्य भ्रमत्व अनुपपत्त्या तत्सिद्धेः। वैदिकस्थले वेदानुरोधेन जायमानं यत् ज्ञानं तद् भ्रमात्मकं न भवति। वेदोत्थज्ञानेन, वेदोत्थं नाम वेदाकाङ्क्षामूलकं यत् ज्ञानं, वेदतात्पर्यकं तात्पर्यानुरोधेन उन्नीयमानं यत् ज्ञानम्, अथवा सामान्यतः वैदिकं यत् ज्ञानं, वैदिकवाक्यसम्बन्धिज्ञानं भ्रमात्मकं न भवति इत्येवं। भ्रमात्मकं कदाचिदपि भवितुं नार्हति इति। इदं कथं साधयितुं शक्यते इत्येवं चिन्त्यते चेत् तत्र भ्रमत्वं द्वेधा उन्नीयते। करणे दोषज्ञानमस्ति चेत् भ्रमत्व उन्नयनं क्रियते, अथवा बाधज्ञानमस्ति चेत् भ्रमत्वम् उन्नीयते। करणे दोषज्ञानं वा अपेक्षते, बाधज्ञानं वा अपेक्षते। यथा प्रथमतः शङ्खः पीतः इति दृश्यते। कामला अवस्थायां शङ्खः पीतः इति दृश्यते। अत्र अयं भ्रमः अस्ति। सः पुरुषः जानाति कामलारोग आगमनात् पूर्वं यः शङ्खः श्वेतवर्णात्मकत्वेन दृश्यमानः आसीत्, स एव शङ्खः पीतरूपेण दृश्यते। कथम् इत्यादि चिन्त्यमाने मम तत्र रोगविशेषः अस्ति, करणे कश्चन दोषः अस्ति। करणं नाम इन्द्रियं, तादृशप्रकृते तादृशकरणे कश्चन दोषः अस्तीति कृत्वा मम इदानीं शुक्लः शङ्खोऽपि पीतः इव दृश्यते, तथा मम भ्रमः जायमानः अस्ति। करणे मम दोषः अस्ति इति कृत्वा एवं जायते इत्येवं चिन्तयति। सम्यगस्ति। यदा चक्षुषि मण्डूकवसायाः अञ्जनं क्रियते, तत्र ऋजुतया विद्यमानोऽपि वंशः सर्पवत् वक्रतया दृश्यते। सर्पः यथा एवं वक्ररूपेण एवं चलति, तद्वत् वंशः दृश्यते वसय अञ्जनं क्रियते चेत्। सः जानाति मम इदानीं चक्षुषि इदम् अस्ति इत्येवं, अतः तद्वशात् मम भ्रमः जायमानः अस्ति इत्येवं जानाति। पूर्वं तेन ज्ञायते अयं वंशः इति। तदुत्तरकाले वसायाः मण्डूकवसया अञ्जनं क्रियते चेत् अन्यथा सर्पवद् दृश्यते इति सः मम तत्र चक्षुषि दोषः कश्चन वर्तते इत्येवं ज्ञातुं प्रभवति। सम्यगस्ति। तद्वत् करणे दोषज्ञानमस्ति चेत् उत्पत्स्यमाने ज्ञाने भ्रमत्व आपादनं कर्तुं शक्यते इति एकम्। बाधज्ञानमस्ति चेदपि भ्रमत्व आपादनं कर्तुं शक्यते। यथा केनचित् उक्तं हृदे पर्वते वह्निर्नास्ति इत्युक्तम्। अस्माभिरिदानीमेव दृष्ट्वा आगतमस्ति पर्वते वह्निरस्ति इति। तादृशबाधज्ञानं यस्मादस्ति तदभाववत्ता निश्चयः यस्मादस्ति प्रत्यक्षेण सिद्धः अस्ति। तस्मात् कश्चित् वदति हृदे वह्निर्नास्ति इति वदति चेदपि तस्य ज्ञानस्य भ्रमत्व उन्नयनं कर्तुं शक्यते इत्येवम्। अतः बाधज्ञानं वा अपेक्षते, करणे दोषज्ञानं वा अपेक्षते। तदस्ति चेत् किं स्वीकर्तुं शक्यते? भ्रमत्व स्वीकर्तुं शक्यते। प्रकृते इदानीं तथा भ्रमत्वसम्पादक
हेतुर्नास्ति। करणे दोषज्ञानं नास्ति, बाधज्ञानं नास्ति। करणे दोषज्ञानं नाम करणमस्ति यत्र वाक्यं एतादृश अंशस्य उन्नयने तादृशवाक्यम् एवञ्च वेदस्थलिङ्गादिप्रेरितोऽहं करोमि इत्यादि व्यवहारः इदं सर्वमस्ति। अत्र क्वचिदपि दोषः अस्माभिरुन्नेतुं न शक्यते। वाक्ये कश्चन दोषः अस्ति वा? न कश्चित् दोषः। व्याकरणरीत्या तु अयं साधुप्रयोगः एव अस्ति, तद्रीत्यापि दोषो नास्ति। दोषः कथं सम्भाव्यते? वाक्ये दोषो नाम व्याकरणरीत्या कश्चित् दोषः स्यात्, तदपि नास्ति। अथवा अत्र अन्यथा उच्चारणीय अन्यथा उच्चारितं वा स्यात् इत्यपि न। उदाहरणार्थं तत्र मुखदोषवशात् कदाचित् अन्यथा निरूपणीयमासीत्, परन्तु अन्यथा निरूपयन्ति पुरुषाः। तत्र मुखदोषवशादेवं भविष्यति कदाचित्। इदानीम् एवं चिन्तितां घटत्वं नित्यम् इत्येवं वक्तव्यमासीत्, परन्तु तत्र झाटित्यवशाद्वा कश्चन दोषवशाद्वा घटः नित्यः इति शब्दप्रयोगः कृतः। सम्यगस्ति। तत्काले वाक्यं व्याकरणरीत्या साधु एव अस्ति, परन्तु घटः नित्यः इति तत्र व्याकरणरीत्या साधुरेव अस्ति, परन्तु अंशः बाधितः अस्ति। सम्यगस्ति। व्याकरणरीत्या साधुर्नाम तत्र पदप्रयोगे कर्तरि कर्मणि इत्यादि व्यवहाराः कर्तरिप्रयोगः कर्मणि प्रयोगः इत्येवं तत्तु सम्यगेव अस्ति, परन्तु अंशः प्रमाणान्तरेण बाधितः इत्येवं किञ्चित् भविष्यति। तथापि अत्र नाम अंशः बाधितः इति तत् किं वक्तव्यमिति चेत् तत्र मुखे तादृशवाक्ये दोषः अस्ति इति अत्रापि बाधज्ञानमित्येव वक्तुं शक्यते इति भवतां भाया। परन्तु मम आशयः कः इति चेत् अन्यथा निरूपयितुं गच्छति पुरुषः, मनसि किमपि अन्यदस्ति, परन्तु उच्चारणकाले ईषत् शब्दः अन्यथा भविष्यति। तथा तद्वदपि अत्र नास्ति। सोऽपि कदाचित् वाक्ये दोषः इति वक्तुं शक्यते, मुखदोषवशात् वाक्ये दोषः इति वक्तुं शक्यते, तथापि अत्र नास्ति। यतोहि सर्वे वैदिकाः इत्थमेव पठन्ति, यजेत स्वर्गकामः इत्येव पठन्ति। अतः व्याकरणदृष्ट्या दोषः इत्यपि न, मुखदोषात् दोषः वक्तुः तत्र ईषत् कश्चन श्रमः अस्ति, तद्वशात् वाक्ये दोषः इत्यपि नास्ति। अतः वाक्ये दोषः वक्तुं न शक्यते, करणे दोषो एतादृशलिङ्गादिप्रेरितोऽहं पचामि इत्यत्रापि अनुपपत्तिर्न। सर्वे जनाः इत्थमेव चिन्तयन्ति, यस्माद् वेदे उक्तं तस्माद् अनुतिष्ठामि इत्येव चिन्तयन्ति। तस्मात् लिङ्गादिनिष्ठत्वाङ्गीकारे बाधकमेव नास्ति। अनन्तरं यागेयं प्रवर्तताम् इत्यादि तथा प्रतीयते इति। अतः अत्र करणांशे किं पदार्थोपस्थितिर्वा भवतु, एतादृशशब्दः वाक्यं वा भवतु, अथवा अन्यत्र क्वचित् अन्यानि तादृश व्यवहारो वा भवतु, कृतिसम्बन्धो वा भवतु, एतत् सर्वं कर्णकुक्षि प्रविष्टं। वेदस्य लिङ्गादिप्रेरितो यागादिकं करोमि इति व्यवहारात् लिङ्गादिनिष्ठत्वं साध्यते, तर्हि सः व्यवहारः अपि कर्णकुक्षि प्रविष्टः। यागादिविषये कृतिसम्बन्धोऽपि कर्णकुक्षि प्रविष्टः। अत्र क्वचिदपि दोषज्ञानं नास्ति अस्माकं। सम्यगस्ति। अत्र दोषः अस्ति इति वक्तुं शक्यते, क्वचिदपि दोषज्ञानं नास्ति। अतः करणे दोषज्ञानं नास्ति। अतः अयं भ्रमः इति वक्तुं न शक्यते, एकं। द्वितीयं, बाधज्ञानमपि नास्ति, इदमित्थं न इति। बाधज्ञानं ह्रदः अथवा पर्वतः वह्निमानेव, वह्न्यभाववान् इति कश्चित् उक्तवान्, न वह्निमानेव इति। तदभाववत्ता निश्चयः, तदभावव्याप्यवत्ता वा निश्चयः तन्नास्ति। अत्र लिङ् शब्दे अलौकिकधर्मो नास्ति इति बाधज्ञानं नास्ति। अथवा अलौकिकधर्माभावव्याप्यः कश्चन अस्ति इत्येवमपि बाधज्ञानं नास्ति। बाधज्ञानं नाम तथा तदभाववत्ता निश्चयो वा तदभावव्याप्यवत्ता निश्चयो वा, तादृश तद्विरुद्धनिश्चयः इत्येवम् अभिप्रायः बाधज्ञानं। नैयायिकानां बाधः एव ग्राह्यः इति न, तद्विरुद्ध अर्थसम्पादकं ज्ञानं तदपि अत्र नास्ति। अलौकिकधर्मः न इति, यतोहि सः अलौकिकः एव अस्ति, भवता न इति प्रत्यक्षादिना वक्तुं न शक्यते अस्ति। अतः तथा बाधज्ञानमपि नास्ति इति कृत्वा भ्रमत्वं वक्तुं न शक्यते। वैदिकस्थले करणे दोषज्ञानं भवता, करणे दोषोन्नयनं भवता कर्तुं न शक्यते।
बाधज्ञानमपि भवता वक्तुं न शक्यते यतोहि अलौकिकविषयः वेदेन प्रतिपाद्यमानः अस्ति इति कृत्वा वेदोत्थज्ञानसामान्यस्य भ्रमत्व अनुपपत्तिः सम्यगस्ति। वैदिकस्थले सर्वे वैदिकास्तथैव पठन्ति अतः वाक्येषु दोषज्ञानमिति वक्तुं वाक्येषु दोषः अस्ति इति भवता वक्तुमेव न शक्यते। एवञ्च पुरुषे दोषः अस्ति इत्यनुरोधेन वाक्ये कदाचित् दोषोन्नयनं स्यात् यथा पुरुषस्य भ्रमः अस्ति पुरुषः मूढः अस्ति मूढः इत्यस्य उन्मत्तः अस्ति अथवा बालः अस्ति बालकः किञ्चित् वदति चेत् तत् तथैव अङ्गीकार्यमिति नास्ति अनन्तरम् उन्मत्तः किञ्चित् वदति चेत् तत् तथैव अङ्गीकार्यमिति नास्ति मूढो वा किञ्चित् वदति चेत् तत् तथैव अङ्गीकार्यमिति कदाचित् न भवति प्रतारकः किञ्चित् वदति चेत् वस्तुनः सिद्धिर्भवति इति निर्बन्धो नास्ति सम्यगस्ति तर्हि अयं न मूढः तादृशवक्तुः अपि आप्तत्वनिश्चयः अपेक्षते अयं बालः तथा उन्मत्तावस्थायां नास्ति मूढावस्थायां नास्ति अयं न प्रतारकः इत्येवं सर्वं ज्ञातव्यं भवति सम्यगस्ति अतः तत्र यद्यपि वाक्यं व्याकरणरीत्या सम्यक् स्यात् नदीतीरे वृक्षे विद्यमाने वृक्षे पञ्चफलानि वर्तन्ते इति वस्तुतः तत्र फलं नास्ति इति चिन्तितं वस्तुतन्त्रे फलं नास्ति परन्तु प्रतारकः वदति पञ्चफलानि सन्ति इति वाक्ये कश्चन दोषः अस्ति वा दोषो नास्ति परन्तु वाक्यस्य स्वतन्त्रतया उच्चारणकर्ता यः प्रतारकः तत्र दोषः अस्ति यतोहि आहार्यज्ञानमस्ति तत्र इदञ्च वाक्यम् आहार्यज्ञानजन्यमस्ति अतः आहार्यज्ञानम् ऐच्छिकमस्ति तस्मात् अत्र दोषः अस्ति तादृशदोषवशात् वाक्यमपि दुष्टं भवति सम्यगस्ति यस्मात् वक्तरि दोषः अस्ति तदनुसारेण वाक्येपि दोषः उन्नेतुं शक्यते करणे दोषः आगतः इति कृत्वा जायमानं ज्ञानं भ्रमात्मकं भवति इति वक्तुं शक्यते परन्तु अत्र वैदिकस्थले पुरुषः एव अस्माभिर्न स्वीक्रियते वेदवाक्यस्य उच्चारणकर्ता अध्यापकः भवति चेदपि अध्यापकस्य इदं स्वतन्त्रं वाक्यं नास्ति अध्यापकस्य अध्यापकेनापि इदमेव वाक्यम् उच्चारितम् अध्यापकस्य परमगुरुणापि इदमेव वाक्यम् उच्चारितमस्ति इति तत्र कश्चित् पुरुषः अस्माभिर्न स्वीक्रियते अतः पुरुषे दोषः अस्ति इति कृत्वा वाक्ये दोषः इत्यपि पक्षः भवता उन्नेतुं न शक्यते अतः वैदिकवाक्यस्थले करणे दोषज्ञानं कथञ्चिदपि न सम्भाव्यते व्याकरणानुरोधेन वा भवतु मुखदोषानुरोधेन वा भवतु अथवा पुरुषः एव उन्मत्तावस्थायामस्ति मूढावस्थायामस्ति प्रतारकः अस्ति तत्काले तदीय आहार्यज्ञानाद्यनुरोधेन तदीयभ्रमाद्यनुरोधेन वा वाक्ये कश्चन दोषः उन्नेतुं शक्यते इति सापि अत्र स्थितिर्नास्ति अत्र पुरुषः एव अस्माभिर्न स्वीक्रियते इति करणे दोषज्ञानं वक्तुमेव न शक्यते अवशिष्यते बाधज्ञानं बाधज्ञानस्याप्यवकाशो नास्ति यतोहि अत्र अलौकिकः विषयः वेदेन प्रतिपाद्यते अलौकिकविषये लौकिकजनानां तत्र बाधज्ञानं वक्तुं न शक्यते इदमित्थं न इति वक्तुं न शक्यते यतोहि तद् अलौकिकः अंशः अस्ति अलौकिके अंशे कथम् इन्द्रियादीनां प्रवृत्तिर्भवति तदभाववत्ता निश्चयः वक्तुं न शक्यते अस्तु तदभावव्याप्यवत्ता निश्चयः इत्यदि उच्यते चेदपि तादृशव्याप्यं नोपलभामहे तस्मादत्र भ्रमत्वं साधयितुं न शक्यते इति कृत्वा अयं पदार्थः सिद्ध्यति अलौकिकः धर्मः लिङ्गादिनिष्ठः सिद्ध्यति यदि हेतुज्ञानं भ्रमात्मकं स्यात् तर्हि अलौकिकधर्मं विनापि अनुमितिः यथा नदीस्थले धूमं विनापि अनुमितिर्भवति धूमज्ञानमस्ति धूमः नास्ति चेदपि अनुमितिर्भवति तद्वत् अलौकिकधर्मः नास्ति तज्ज्ञानात् अनुमितिः इति भवता वक्तुं शक्यते स्म परन्तु तथा नास्ति ज्ञानस्य भ्रमत्वं न स्वीक्रियते अस्माभिः अतः अलौकिकधर्मस्य साधनं कर्तुं शक्यते तस्मिन् यागविषयककृतिविषयिता च न ज्ञानादिविषयिता साधारणी अतिरिक्ता वा तस्मिन् अलौकिके धर्मे या अस्माभिः स्वीकृता विषयिता यागविषयककृतिविषयिता आकारकत्वं नाम विषयिता भवति यागविषयककृतिविषयिता यागविषयिणी या कृतिः तद्विषयित्वं तन्निरूपितविषयिता या स्वीकृता सा ज्ञानादिविषयिता साधारणी न
ज्ञानादिविषयिता साधारणी इति पञ्चसु पदार्थेषु विषयिता अस्ति। ज्ञानीयविषयिता अन्या, इच्छीयविषयिता अन्या अस्ति। ज्ञाने विषयितानुरोधेन, ज्ञानीयविषयितानुरोधेन इदमित्थमस्ति इति व्यवहारः प्रयुज्यते। इच्छीयविषयितानुरोधेन इदमित्थं भवतु इति व्यवहारः प्रयुज्यते। सम्यगस्ति। भूतले घटः अस्ति इत्येवमस्ति, ज्ञानमस्ति चेत् व्यवहारः कथं भवति? भूतले घटः अस्ति, भूतले घटः, भूतलं घटवत् इति व्यवहारः भवति। तादृशव्यवहारप्रयोजिका अस्ति तत् ज्ञानीयविषयिता। इच्छानिष्ठाविषयिता कथं प्रयोजयति इति चेत् मम एतद् भवतु अथवा भूतले घटः भवतु इत्येवम् आकारतां प्रयोजयति। सम्यगस्ति। अतः अनयोः विषयितयोः भेदः अस्ति, व्यवहारभेदः अस्ति। इच्छां द्योतयितुं यः व्यवहारः आकारः सः अन्यादृशः, ज्ञानादिकं द्योतयितुं यः व्यवहारः आकारः सः अन्यादृशः अस्ति इति कृत्वा तदनुरोधेन तत् प्रयोजकः अंशोऽपि अन्यः विषयिताप्यन्या अन्या अस्ति इत्यवश्यम् अङ्गीकार्यम्। प्रकृते च अस्मिन् नाम अलौकिके धर्मे अलौकिकधर्मानुरोधेन कीदृशः आकारः अस्माभिरवगम्यते इति चेत् यागेयं आकारः अवगम्यते। तस्मात् इयं विषयिता ज्ञानविषयिता साधारणी इति वक्तुं न शक्यते। ज्ञानस्थले च कथं भवति? यागविषयकप्रवृत्तिरस्ति, इयं प्रवृत्तिः यागविषयिणी इत्येवं भवति। परन्तु तथा अत्र नास्ति, प्रवर्तताम् इत्येवम् आकारः अस्ति इति कृत्वा ज्ञानादिविषयिता साधारणी इयं विषयिता नास्ति, अपि तु अन्या। अस्तु, तर्हि अतिरिक्ता वा? अतिरिक्तापि न, गौरवं स्यात्। अतिरिक्ता इत्यनेन इदानीं पञ्चविषयिताः वर्तन्ते। ज्ञानविषयिता अन्यादृशी, इच्छानिष्ठविषयिता अन्यादृशी, द्वेषनिष्ठविषयिता अन्यादृशी, अनन्तरम् एतत् कृतिनिष्ठाविषयिता अन्यादृशी भवति। संस्कारनिष्ठाविषयितापि, संस्कारनिष्ठाविषयिता ज्ञाननिष्ठविषयिता समानजाति इति वक्तुं शक्यते, यतोहि ज्ञानानुरोधेन संस्कारः भवति इति कृत्वा। संस्कारः अपि तत्र अलौकिकधर्मः नाम लौकिकेन्द्रिय अग्राह्यः अस्ति। अतः तत्र आकारादिकं न भवति। विषयिता कीदृशी अस्ति इति उन्नेयमेव भवति। आकारानुरोधेन विषयितानिर्णयः इत्यादि तत्र वक्तुं न शक्यते। अस्तु, एतदपेक्षया पञ्चमी काचन अतिरिक्तविषयिता स्वीक्रियते वा इति चेत् न, गौरवं भवति। अतः अतिरिक्तापि न, ज्ञानादिविषयिता साधारणी इत्यपि न स्वीक्रियते। विषयितात्वेन विषयिता ज्ञानादिसाधारणी इत्यपि न, अतिरिक्ता इत्यपि न। यत् विषयित्वं क्लुप्तं तदपेक्ष्य अतिरिक्तं विषयित्वम् इत्यपि न। तर्हि किम्? अपि तु पाकेयं प्रवर्तताम् इत्यादि लौकिकेच्छानिष्ठविषयिता साधारणी। पाकेयं प्रवर्तताम् इत्यादि लौकिक इच्छा निष्ठया विषयिता, तादृशविषयिता साधारणी इयं विषयिता, नाम इच्छाविषयिता साधारणी विषयिता स्वीक्रियते। परन्तु इच्छाविषयिता साधारणी इत्युच्यते पुनः श्रमः भवति। किमर्थम्? इच्छा एवमपि मम एतद् भवतु इति स्वतःसिद्ध इष्टसाधनत्वादि ज्ञात्वा यः प्रवर्तते, तत्र इच्छा कीदृशी अस्ति? पाकः कृतिसाध्यः भवतु, कृतिसाध्यं भवतु इत्येवम् इच्छा अस्ति। अतः उच्यते इच्छा सामान्यनिष्ठविषयिता भिन्ना, विषयितापेक्षया इयं विषयिता भिन्ना। इच्छा सामान्यनिष्ठविषयितापेक्षया इयं विषयिता भिन्ना, पाकेयं प्रवर्ततामित्यादि लौकिक इच्छानिष्ठविषयिता साधारणी। सम्यगस्ति। नाम अन्ततो गत्वा लोके या प्रवर्तना अस्ति, प्रवर्तनात्मिका इच्छा अस्ति, लोके या प्रवर्तनात्मिका इच्छा अस्ति, तादृशप्रवर्तनात्मिकायाम् इच्छायां विद्यमानाया विषयिता, तद्विषयिता समानजातीया विषयिता अलौकिके धर्मे कल्प्यते। इच्छा सामान्यनिष्ठाया विषयिता तत् समानजातीयत्वं नेष्यते। इच्छा सामान्यनिष्ठविषयिता इति स्वीक्रियते, सा व्यापिका भवति। स्वतःसिद्ध इष्टसाधनत्वाद्युत्तरकालिक ग्रहणोत्तरकालिक इच्छायाम् आकारः अन्यादृशो भवति।
अतः तादृशविषयिता अत्र स्वीकर्तुं न शक्यते। अतः तदपेक्षया भिन्ना लोके या प्रवर्तनारूपिणी इच्छा अस्ति तन्निष्ठविषयिता समानजातीया साधारणी इत्येवं कल्प्यते। लिङ्गाद्यर्थमात्रनिष्ठा वैदिकस्थले लिङ्गाद्यर्थेष्वेव आदिशब्देन लोट् ग्राह्यं तत्रैव स्वीक्रियते। किं तत्र प्रमाणम्? अनुगतप्रतीतेरेव तत्र प्रमाणत्वात् इत्येवं तादृश अनुगतप्रतीतिरस्ति। अत्र स्वाध्यायः अध्येतव्यः तादृशतव्यप्रत्ययः अस्ति इति कृत्वा अस्माभिः पठनं क्रियते। अहरः सन्ध्यामुपासीत तथा लिङ्प्रत्ययः अस्ति इति कृत्वा क्रियते। इत्येवं रूपेण तथा अनुगतप्रतीतिरस्ति तादृश अनुगत यागेयं प्रवर्तताम् इत्याकारकत्वञ्च अवगम्यते। सन्ध्यावन्दनेयं प्रवर्तताम् इत्याकारकत्वञ्च अवगम्यते। अनन्तरं स्वाध्यायाध्ययने अस्य प्रवृत्तिर्भवतु इत्याकारकत्वञ्च अवगम्यते। अतः सर्वत्र प्रवर्तताम् इत्याकारकत्वम् अवगम्यते। तद् लिङ् लोट् अस्ति चेदेव अवगम्यते। अतः लिङ्गाद्यर्थमात्रनिष्ठत्वम् अनुगतप्रतीत्या सिद्ध्यति। इच्छानिष्ठविषयिता नाम तादृश प्रवर्तनारूपिणी लौकिकीया इच्छा तन्निष्ठविषयिता साधारणी इत्यपि ज्ञातुं शक्यते। इदं सर्वम् अनुगतप्रतीत्यनुरोधेन अस्माभिः साधयितुं शक्यते इत्येव अंशः अत्र दृष्टः। तदुत्तरकाले व्याख्यानादिकमस्ति अत्र स्थापयामः। नमस्कारः।